प्राणायकादिनं घनाघनतं सप्तकलनगुणान्नभश्च वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् साक्षादरीतेन समस्तशास्त्रैः युक्तस्तथा भावत एव सद्भिः साक्षादरीतेन समस्तशास्त्रैः युक्तस्तथा भावत एव सद्भिः किन्तु प्रभुता प्रिय एव तस्य वन्दे गुरश्रीचरणरविन्दम् प्रभुता प्रिय एव तस्य वन्दे गुरश्रीचरणरविन्दम् संसारधामार्णललीयलोक प्राणायकादिन घनाघनत्यम् सकलनगुणार्णवश्च वन्दे गुरश्रीचरणरविन्दम् यस्य प्रसादात् भगवत्प्रसाद यस्य प्रसादात् न गति कुतोऽपि यस्य प्रसादात् भगवत्प्रसाद यस्य प्रसादात् न गति कुतोऽपि गायं स्तुवं तस्य यशस्ति सन्धं गायं स्तुवं तस्य यशस्ति सन्धं वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् संसारदावानलनिरलोक प्राणायकादिन घनाघनत्यम् सकलनगुणार्णवश्च वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् प्राणायकादिन घनाघनतम् सकलनगुणार्णवश्च वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम् वन्दे गुरश्रीचरणरविन्दम्. The following is a class on the Srimad Bhagavatam, second canto, third chapter, text number 23, given by His Divine Grace, A.C. Bhaktivedanta Swami Prabhupada, recorded on June 20th, 1972, in Los Angeles. Time who receives the dust of the feet of a pure devotee of the Lord upon his head certainly is a dead body, and the person who has never experienced the flavor of the tulsi leaves from the lotus feet of the Lord is also a dead body, although breathing. Prahlad Maharaj was asked by his father, how did you develop the Krishna consciousness? So he replied
that Naishangmatistavadurukramangi, this Krishna consciousness cannot be developed Prishakti anartha upasamo jadat. Krishna consciousness, development of Krishna consciousness means anartha upasama. Anartha means things we do not require. Anartha. Artha, anartha. Artha means which is essentially required. And anartha means which is not required. Artificially we have requisition.